तमन्नवमायतनम् आयतनवान् भवति एवं भेद यो भानायतनं भेद आयतनवान् भवति नक्षत्राणि वा वामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं भेद आयतनवान् भवति आभो वैः नक्षत्राणामायतनम् आयतनवान् भवति एवं भेद यो भामायतनं भेद आयतनवान् भवति चन्द्रमाभो वामायतनम् आयतनवान् भवति यच्चन्द्रमसायतनं भेद आयतनवान् भवति आभो वैः चन्द्रमसायतनम् आयतनवान् भवति एवं भेद यो भामायतनं भेद आयतनवान् भवति पच्छन्यो वा वामायतनम् आयतनवान् भवति यावच्छन्यस्यायतनं भेद आयतनवान् भवति आभो वैः पच्छन्यस्यायतनम् आयतनवान् भवति एवं भेद यो भामायतनं भेद आयतनवान् भवति यो अप्सुनामं प्रतिष्ठितं भेद तस्य वा तिष्ठति राधा